हरि ओम गणानांत्वा गणपति गुंहवामहे प्रियाणांत्वा प्रियपति गुंहवामहे निधीनांत्वा निधिपति गुंहवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम गायत्री त्रिष्टुभुजगत्या निष्टुपंक्त्या सह बृहत्स्नेहा ककुशुचिभिः संयन्तुत्वा द्विपदाजाश्चतुपदास्त्रिपदाजाश्च खट्पदाः विछन्दाजाश्च सछन्दाः शुचिभिः संयन्तुत्वा सहस्तौ माः सह छन्दस आवृतः सह प्रमारिकयः सप्त दैव्याः पूर्वेखां पन्था मनुदृश्य धीरा अन्वालेभिरैरतियो नरस्मिन्न जज्जाग्रतौ दूरमुदैति दैवन्तदुसुप्तस्य तथैवैति दूरंगमंज्योतिकांज्योतिरेकन्तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे कुधीराः यदपूर्वं यक्षमन्तः प्रजानन्तन्मे मनः शिवसंकल्पमस्तु जत्प्रजयान्नमुत चेतो धृतिश्च जज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भाविक्यत्परिगृहीतममृतेन सर्वं येन जज्यस्तायते सप्तहूता तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः सामजजुगुङ्कि जस्मिन् प्रतिष्ठिता रथना भाविवाराः जस्मिश्चितगुं सर्वमूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिव जन्मनुकयान्ये नीयते भीसुविर्वाजिन इव प्रतिष्ठञ्जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम्।